श्रीगुरुभ्यो नमः। श्रीमन्नारायणीयं दशकं 43 तृणावर्तवधवर्णनम्। त्वामेकदा गुरुमरुत्पुरनाथवोढुं गाढाधिरूढगरिमाणम् अपारयन्ती माता निधाय शयने किमिदं बतेति ध्यायन्त्यचेष्टतगृहेषु निविष्टशङ्का। तावत् विदूरम् उपकर्णितघोरघोष व्याजृम्भिपांसुपटली परिपूरिताशः वात्यावपुस्स किल दैत्यवरः तृणावर्ताख्यो जहार जनमानसहारिणं त्वाम्। उद्दामपांसुतिमिराहत दृष्टिपाते द्रष्टुं किमप्यकुशले पशुपाललोके हा बालकस्य किमिति त्वदुपान्तमाप्ता माता भवन्तमविलोक्य भृशन्रुरोद। तावत् स दानववरोऽपि च दीनमूर्तिः भावत्कभार परिधारणलूनवेगः सङ्कोचमापतदनु क्षतपांसु घोषे व्यतायत भवज्जननीनिनादः। रोदोपकर्णनवशात् उपगम्य गेहं क्रन्दत्सु नन्दमुखगोपकुलेषु दीनः त्वां दानवस्तु अखिलमुक्तिकरं मुमुक्षुः त्वय्यप्रमुञ्चति पपात वियत्प्रदेशात्। रोदाकुलास्तदनु गोपगणा बहिष्ठपाषाणपृष्ठभुवि देहम् अतिस्थविष्ठं प्रैक्षन्त हन्त निपतन्त ममुष्य वक्षसि अक्षीणमेव च भवन्तम् अलं हसन्तम्। ग्रावप्रपातपरिपिष्टगरिष्ठदेह भ्रष्टासुदुष्टदनुजोपरि धृष्टहासम् आज्ञानम् अम्बुजकरेण भवन्तमेत्य गोपादधुर्गिरिवरादिव नीलरत्नम्। एकैकमाशु परिगृह्य निकामनन्दन्नन्दादिगोप परिरब्धविचुम्बिताङ्गम् आदातु कामपरिशङ्कितगोपनारी हस्ताम्बुजप्रपतितं प्रणुमो भवन्तम्। भूयोऽपि किन्नु कृणुमः प्रणतार्तिहारी गोविन्द एव परिपालयतात्सुतन्नः इत्यादि मातरपितृप्रमुखैस्तदानीं सम्प्रार्थितः त्वदवनाय विभो त्वमेव। वातात्मकं दनुजमेवम् अयि प्रधून्वन् वातोद्भवान् मम गदान् किमु नोऽधुनोषि किं वा करोमि पुनरपि अनिलालयेश निःशेषरोगशमनं मुहुरर्थये त्वाम्। श्रीहरये नमः। गोपिका जीवनस्मरणं गोविन्दा गोविन्दा। ॐ तत्सत् सर्वं श्रीकृष्णार्पणमस्तु।